धम्मे मे सुमनस्समाना मे सुमनस्समाना दिवि देवाः देवा वसवो देवा वसवः वसवो दीर्घं वसवो दीर्घं दीर्घमायुः आयुर्त्यायुः अग्निर्वसवो भवः आदित्याय तेजो भवः विष्णुः श्रीमान् भवः ब्रह्मरायुर्वान् भवः धान्यं धनं वशवत्राभं सदहं वस्वरं दीर्घमायुः शतमानं भवति शतायुः पुरुषशतेन्द्रियायुष्येवेन्द्रिये प्रतिष्ठति। श्रीभूरीलासमेव अनंत वैकुंठ वेंकटेश्वर स्वामी देवता संपूर्णता अनुग्रहस्तु सकल शरीर आरोग्यता शुद्धिरस्तु सकल वंशाभिवृद्धिरस्तु।